चरकसंहिता सूत्रस्थानं षड्विंशोऽध्यायः। आत्रेयभद्रकाप्यीयः। अथात आत्रेयभद्रकाप्यीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। आत्रेयो भद्रकाप्यश्च शाकुन्तेयस्तथैव च पूर्णाक्षश्चैव मौद्गल्यो हिरण्याक्षश्च कौशिकः। यः कुमारशिरा नाम भरद्वाजः स चानघः। श्रीमान् वार्योविदश्चैव राजा मतिमतां वरः। निमिश्च राजा वैदेहो बडिशश्च महामतिः। काङ्कायनश्च बाह्लीको बाह्लीकभिषजां वरः। एते श्रुतवयो वृद्धा जितात्मानो महर्षयः। वने चैत्ररथे रम्ये समीयुर्विजिहीर्षवः। तेषां तत्रोपविष्टानामियमर्थवती कथा बभूवार्थविदां सम्यग्रसाहारविनिश्चये। एक एव रस इत्युवाच भद्रकाप्यः। यं पञ्चानामिन्द्रियार्थानामन्यतमै जिह्वावैषयिकं भावमाचक्षते कुशलाः स पुनरुदकादनन्य इति। द्वौ रसाविति शाकुन्तेयो ब्राह्मणः छेदनीय उपशमनीयश्चेति। त्रयो रसा इति पूर्णाक्षो मौद्गल्यः छेदनीयोपशमनीयसाधारणा इति। चत्वारो रसा इति हिरण्याक्षः कौशिकः स्वादुरहितश्च अस्वादुरहितश्च अस्वादुरहितश्चेति। पञ्चरसा इति कुमारशिरा भरद्वाजः भौमौदकाग्नेयवायव्यान्तरिक्षाः। षड्रसा इति वार्योविदो राजर्षिः गुरुलघुशीतोष्णस्निग्धरूक्षाः। सप्तरसा इति निमिर्वैदेहः मधुराम्ललवणकटुतिक्तकषायक्षाराः। अष्टौ रसा इति बडिशो धामार्गवः मधुराम्ललवणकटुतिक्तकषायक्षाराव्यक्ताः। अपरिसङ्ख्येया रसा इति काङ्कायनो बाह्लीकभिषक् आश्रयगुणकर्मसंस्वादविशेषाणामपरिसङ्ख्येयत्वात्। षडेव रसा इत्युवाच भगवान् आत्रेयः पुनर्वसुः। मधुराम्ललवणकटुतिक्तकषायाः तेषां षण्णां रसानां छेदनोपशमने द्वे कर्मणि। तयोर्मिश्रीभावात् साधारणत्वं स्वाद्वस्वादुता भक्तिः हिताहितौ प्रभावौ पञ्चमहाभूतविकारास्त्वाश्रयाः। प्रकृतिविकृतिविचारदेशकालवशाः तेषु आश्रयेषु द्रव्यसंज्ञकेषु गुणा गुरुलघुशीतोष्णस्निग्धरूक्षाद्याः। क्षरणात् क्षारः नासौ रसः द्रव्यं तदनेकरससमुत्पन्नमनेकरसं कटुकलवणभूयिष्ठमनेकेन्द्रियार्थसमन्वितं करणाभिनिर्वृत्तम्। अव्यक्तिभावस्तु खलु रसानां प्रकृतौ भवत्यनुरसेऽनुरससमन्विते वा द्रव्ये। अपरिसङ्ख्येयत्वं पुनस्तेषामाश्रयादीनां भावानां विशेषापरिसङ्ख्येयत्वान्न युक्तम्। एकैकोऽपि येषामाश्रयादीनां भावानां विशेषानाश्रयते विशेषापरिसङ्ख्येयत्वात् न च तस्मादन्यत्वमुपपद्यते। परस्परसंसृष्टभूयिष्ठत्वान्न चैषामभिनिर्वृत्तेर्गुणप्रकृतीनामपरिसङ्ख्येयत्वं भवति। तस्मान्न संसृष्टानां रसानां कर्मोपदिशन्ति बुद्धिमन्तः। तच्चैव कारणमपेक्षमाणाः षण्णां रसानां परस्परेणासंसृष्टानां लक्षणपृथक्त्वमुपदेक्ष्यामः। अग्रे तु तावद्द्रव्यभेदमभिप्रेत्य किञ्चिदभिधास्यामः। सर्वं द्रव्यं पाञ्चभौतिकमस्मिन्नर्थे तच्चेतनावदचेतनै च तस्य गुणाः शब्दादयो गुर्वादयश्च द्रवान्ताः कर्म पञ्चविधमुक्तं वमनादि।
तत्र द्रव्याणि गुरुखर कठिन मंद स्थिर विशद सांद्र स्थूल गंधगुण बहुलानि पार्थिवानि तान्युपचय संघात गौरव स्थैर्यकराणि द्रवस्निग्ध शीतमंद मृदु पिच्छिल रसगुण बहुलान्याप्यानि तान्युपक्लेद स्नेहबंध विष्यन्द मार्दव प्रह्लादकराणि उष्णतीक्ष्ण सूक्ष्म लघुरूक्ष विशद रूपगुण बहुलानि आग्नेयानि तानि दाहपाकप्रभा प्रकाश वर्णकराणि लघुशीत रूक्ष खर विशद सूक्ष्म स्पर्शगुण बहुलानि वायव्यानि तानि रौक्ष्य ग्लानि विचार वैशद्य लाघवकराणि मृदु लघु सूक्ष्म श्लक्ष्ण शब्दगुण बहुलानि आकाशात्मकानि तानि मार्दव सौशीर्य लाघवकराणि अनेनोपदेशेन नानौषधिभूतै जगति किंचिद्द्रव्यमुपलभ्यते तान् युक्तिमर्थै च तन्तमभिप्रेत्य न तु केवलं गुणप्रभावादेव द्रव्याणि कार्मुकाणि भवन्ति द्रव्याणि हि द्रव्यप्रभावाद् गुणप्रभावाद् द्रव्यगुणप्रभावाच्च तस्मिंस्तस्मिन् काले तत्तदधिकरणमासाद्य तान् च युक्तिमर्थै च तन्तमभिप्रेत्य यत् कुर्वन्ति तत्कर्म येन कुर्वन्ति तद्वीर्यं यत्र कुर्वन्ति तदधिकरणं यदा कुर्वन्ति स कालः यथा कुर्वन्ति स उपायः यत् साधयन्ति तत्फलम् भेदश्चैषान् त्रिषष्टिविधविकल्पो द्रव्यदेशकालप्रभावाद् भवति तमुपदेक्ष्यामः स्वादुरम्लादिभिर्योगं शेषैरम्लादयः पृथक् यान्ति पञ्चदशैतानि द्रव्याणि द्विरसानि तु पृथगम्लादियुक्तस्य योगः शेषैः पृथक् भवेत् मधुरस्य तथाम्लस्य लवणस्य कटोस्तथा त्रिरसानि यथासङ्ख्यं द्रव्याण्युक्तानि 20 वक्ष्यन्ते तु चतुष्केण द्रव्याणि 15 च स्वाद्वम्लौ सहितौ योगं लवणाद्यैः पृथक् गतौ योगं शेषैः पृथग् ज्ञातश्चतुष्करससङ्ख्यया सहितौ स्वादुलवणौ तद्वत् कट्वादिभिः पृथक् युक्तौ शेषैः पृथग् योगं यातः स्वादूषणौ तथा कट्वाद्यैरम्ललवणौ संयुक्तौ सहितौ पृथक् यातः शेषैः पृथग् योगं शेषैरम्लकटु तथा युज्यते तु कषायेण सतिक्तौ लवणोषणौ षट्तु पञ्चरसान्याहुरेकैकस्यापवर्जनात् षट्चैवैकरसानि स्युरेकं षड्रसमेव तु इति त्रिषष्टिर्द्रव्याणां निर्दिष्टा रससङ्ख्यया त्रिषष्टिः स्यात्वसङ्ख्येया रसानुरसकल्पनात् रसास्तरतमाभ्यां तां संख्यामतिपतन्ति हि संयोगाः 57 कल्पना तु 63 रसानां तत्र योग्यत्वात् कल्पिता रसचिन्तकैः क्वचिदेको रसः कल्प्यः संयुक्ताश्च रसाः क्वचित् दोषौषधादीन् संचिन्त्य भिषजा सिद्धिमिच्छता द्रव्याणि द्विरसादीनि संयुक्तांश्च रसान् बुधाः रसानेकैकशो वापि कल्पयन्ति गदान् प्रति यः स्याद्रसविकल्पज्ञः स्याच्च दोषविकल्पवित् न स मुह्येद्विकाराणां हेतुलिङ्गोपशान्तिषु व्यक्तः शुष्कस्य चादौ च रसो द्रव्यस्य लक्ष्यते विपर्ययेणानुरसो रसो नास्ति हि सप्तमः परापरत्वे युक्तिश्च संख्या संयोग एव च विभागश्च पृथक्त्वं च परिमाणमथापि च संस्कारोऽभ्यास इत्येते गुणाज्ञेयाः परादयः सिद्ध्युपायाश्चिकित्साया लक्षणैस्तान् प्रचक्ष्महे
देशकालवयोमान पाकवीर्यरसादिषु परापरत्वे युक्तिश्च योजना यातु युज्यते। संख्या स्यात् गणितं योगः सह संयोग उच्यते। द्रव्याणां द्वन्द्वसर्वैककर्मजो नित्य एव च। विभागस्तु विभक्तिः स्याद् वियोगो भागशो ग्रहः। पृथक्त्वं स्यादसंयोगो वैलक्षण्यमनेकता। परिमाणं पुनर्मानं संस्कारः करणं मतं। भावाभ्यसनमभ्यासः शीलनं सततक्रिया। इति स्वलक्षणैरुक्ता गुणाः सर्वे परादयः। चिकित्सायैरविदितैर्न यथावत् प्रवर्तते। गुणा गुणाश्रया नोक्तास्तस्माद् रसगुणान् भिषक्। विद्याद् द्रव्यगुणान् कर्तुरभिप्रायाः पृथग्विधाः। अतश्च प्रकृतं बुद्ध्वा देशकालान्तराणि च तन्त्रकर्तुरभिप्रायानुपायांश्चार्थमादिशेत्। षड्विभक्तिः प्रवक्ष्यामि रसानामत उत्तरं। षट्पञ्चभूतप्रभवाः संख्याताश्च यथा रसाः। सौम्याः खल्वापोऽन्तरिक्षप्रभवाः प्रकृतिशीता लघ्व्यश्चाव्यक्तरसाश्च। तास्त्वन्तरिक्षाद्भ्रश्यमाना भ्रष्टाश्च पञ्चमहाभूतगुणसमन्विता। जङ्गमस्थावराणां भूतानां मूर्तिरभिप्रीणयन्ति। तासु मूर्तिषु षडभिमूर्च्छन्ति रसाः। तेषां षण्णां रसानां सोमगुणातिरेकान् मधुरो रसः। पृथिव्यग्निभूयिष्ठत्वादम्लः। सलिलाग्निभूयिष्ठत्वाल्लवणः। वायवग्निभूयिष्ठत्वात् कटुकः। वायवाकाशातिरिक्तत्वात् तिक्तः। पवनपृथिवीव्यतिरेकात् कषाय इति। एवमेषां रसानां षट्त्वमुपपन्नं। न्यूनातिरेकविशेषान् महाभूतानां भूतानामिव स्थावरजङ्गमानान् नानावर्णाकृतिविशेषाः। षड्ऋतुकत्वाच्च कालस्योपपन्नो महाभूतानां न्यूनातिरेकविशेषः। तत्राग्निमारुतात्मका रसाः प्रायेणोर्ध्वभाजः। लाघवादुत्प्लवनत्वाच्च वायोरूर्ध्वज्वलनत्वाच्च वह्नेः। सलिलपृथिव्यात्मकास्तु प्रायेणाधोभाजः। पृथिव्या गुरुत्वान्निम्नगत्वाच्चोदकस्य व्यामिश्रात्मकाः पुनरुभयतो भाजः। तेषां षण्णां रसानामेकैकस्य यथाद्रव्यं गुणकर्माण्यनुव्याख्यास्यामः। तत्र मधुरो रसः शरीरसात्म्याद्रसरुधिरमांसमेदोऽस्थिमज्जौजः शुक्राभिवर्धन। आयुष्यः षडिन्द्रियप्रसादनो बलवर्णकरः। पित्तविषमारुतघ्नस्तृष्णा दाहप्रशमनस्त्वच्चः। केश्यः कण्ठ्योबल्यः प्रीणनो जीवनस्तर्पणो। ब्रूहणः स्थैर्यकरः क्षीणक्षतसन्धानकरो। घ्राणमुखकण्ठौष्ठजिह्वाप्रह्लादनो दाहमूर्च्छाप्रशमनः। षट्पदपिपीलिकानामिष्टतमः स्निग्धः शीतो गुरुश्च। स एवं गुणोऽप्येक एवात्यर्थमुपयुज्यमानः। स्थौल्यं मार्दवमालस्यमतिस्वप्नं गौरवमनन्नाभिलाषमग्नेर्दौर्बल्यमास्य कण्ठयोर्मांसाभिवृद्धिं। श्वासकाशप्रतिश्यायालसक शीतज्वरानाहास्यमाधुर्य वमथु संज्ञास्वरप्रणाश। गलगण्डगण्डमाला श्लीपद गलशोफ बस्तिधमनी। गलोपलेपाक्ष्यामयाभिष्यन्दा नित्येवं प्रभृतीन् कफजान् विकारान् उपजनयति। अम्लोरसो भक्तं रोचयति अग्निं दीपयति। देहं बृंहयति ऊर्जयति मनो बोधयति। इन्द्रियाणि दृढीकरोति बलं वर्धयति। वातमनुलोमयति हृदयं तर्पयति। आस्यमास्रावयति
भुक्तमपकर्षयति क्लेदयति जरयति प्रीणयति लघुरुष्णः स्निग्धश्च। स एवं गुणोऽप्येक एवात्यर्थमुपयुज्यमानो दन्तान् हर्षयति तर्षयति सम्मीलयत्यक्षिणी संवेजयति लोमानि कफं विलापयति पित्तमभिवर्धयति रक्तं दूषयति मांसं विदहति कायं शिथिलीकरोति क्षीणक्षतकृशदुर्बलानां श्वयथुमापादयति अपि च क्षताभिहतदष्टदग्धभग्नशूनप्रच्युतावमूत्रित परिसर्पितमर्दितच्छिन्नभिन्न विश्लिष्टोद्विद्धोत्पिष्टादीनि पाचयत्याग्नेयस्वभावात् परिदहति कण्ठमुरो हृदये च। लवणोरसः पाचनः क्लेदनो दीपनश्चावनश्छेदनो भेदनस्तीक्ष्णः सरो विकास्यधः स्रंस्यवकाशकरो वातहरः स्तम्भबन्धसङ्घातविधमनः सर्वरसप्रत्यनीकभूतः आस्यमास्रावयति कफं विक्षन्दयति मार्गान् विशोधयति सर्वशरीरावयवान् मृदूकरोति रोचयत्याहारम् आहारयोगी नात्यर्थं गुरुः स्निग्ध उष्णश्च। स एवं गुणोऽप्येक एवात्यर्थमुपयुज्यमानः पित्तं कोपयति रक्तं वर्धयति तर्षयति मूर्च्छयति तापयति दारयति कुष्णाति मांसानि प्रगालयति कुष्ठानि विषं वर्धयति शोफान् स्फोटयति दन्तांश्चावयति पुंस्त्वमुपहन्ति इन्द्रियाण्युपरुणद्धि वलिपलितखालित्यमापादयति अपि च लोहितपित्ताम्लपित्तविसर्पवातरक्त विचर्चिकेन्द्रलुप्तप्रभृतीन् विकारान् उपजनयति। कटुको रसो वक्त्रं शोधयति अग्निं दीपयति भुक्तं शोषयति घ्राणमास्रावयति चक्षुर्विरेचयति स्फुटीकरोतीन्द्रियाणि अलसकश्वयथूपचयोदर्दाभिष्यन्दः स्नेहस्वेद क्लेदमलानुपहन्ति रोचयत्यशनं कण्डूर्विनाशयति व्रणानवसादयति कृमीन् हिनस्ति मांसं विलिखति शोणितसङ्घातं भिनत्ति बन्धांश्छिनत्ति मार्गान् विवृणोति श्लेष्माणं शमयति लघुरुष्णो रूक्षश्च। स एवं गुणोऽप्येक एवात्यर्थमुपयुज्यमानो विपाकप्रभावात् पुंस्त्वमुपहन्ति रसवीर्यप्रभावान् मोहयति ग्लापयति सादयति कर्षयति मूर्च्छयति नमयति तमयति भ्रमयति कण्ठं परिदहति शरीरतापमुपजनयति बलं क्षिणोति तृष्णाय जनयति अपि च वायवग्निगुणबाहुल्याद्भ्रमदवथु कम्पतोदभेदैश्चरणभुज पार्श्वपृष्ठप्रभृतिषु मारुतजान् विकारान् उपजनयति। तिक्तो रसः स्वयमरोचिष्णुरप्यरोचकघ्नो विषघ्नः कृमिघ्नो मूर्च्छादाहकण्डूकुष्ठ तृष्णाप्रशमनस्त्वङ्मांसयोः स्थिरीकरणो ज्वरघ्नो दीपनः पाचनः स्तन्यशोधनो लेखनः क्लेदमेदो वसामज्जलसिका पूयस्वेदमूत्रपुरीष पित्तश्लेष्मोपशोषणो रूक्षः शीतो लघुश्च। स एवं गुणोऽप्येक एवात्यर्थमुपयुज्यमानो रौक्ष्यात् खरविशदस्वभावाच्च रसरुधिरमांसमेदोऽस्थिमज्ज शुक्राण्युच्छोषयति स्रोतसां खरत्वमुपपादयति बलमादत्ते कर्षयति ग्लपयति मोहयति भ्रमयति वदनमुपशोषयति अपरांश्च वातविकारान् उपजनयति। कषायो रसः संशमनः संग्राही संधानकरः पीडनो रोपणः शोषणः स्तम्भनः श्लेष्मरक्तपित्तप्रशमनः शरीरक्लेदस्योपयोक्ता रूक्षः शीतो लघुश्च। स एवं गुणोऽप्येक
एवात्यर्थमुपयुज्यमान आस्यं शोषयति, हृदयं पीडयति, उदरमाध्मापयति, वाचं निगृह्णाति, श्रोतांस्यवबध्नाति, श्यावत्वमापादयति, पुंस्त्वमुपहन्ति, विष्टभ्यजरां गच्छति, वातमूत्रपुरीषरेतांस्यवगृह्णाति, कर्षयति, ग्लपयति, तर्षयति, स्तम्भयति, खरविशदरूक्षत्वात्, पक्षवधग्रहापतानकार्दितप्रभृतींश्च वातविकारानुपजनयति। इत्येवमेते षड्रसाः पृथक्त्वेनैकत्वेन वा मात्रशः सम्यगुपयुज्यमाना उपकाराय भवन्ति अध्यात्मलोकस्य, अपकारकराः पुनरतोऽन्यथा भवन्ति उपयुज्यमानाः। तान् विद्वान् उपकारार्थमेव मात्रशः सम्यगुपयोजयेदिति। भवन्ति चात्र शीतं वीर्येण यद्द्रव्यं मधुरं रसपाकयोः, तयोरम्लै यदुष्णै च यद्द्रव्यं कटुकं तयोः। तेषां रसोपदेशेन निर्देश्यो गुणसङ्ग्रहः, वीर्यतो विपरीतानां पाकतश्चोपदेक्ष्यते। यथापयो यथा सर्पिर्यथा वा चव्यचित्रकौ, एवमादीनि चान्यानि निर्दिशेद्रसतोऽभिषक्। मधुरं किञ्चिदुष्णं स्यात् कषायं तिक्तमेव च, यथा महत्पञ्चमूलं यथाब्जानूपमामिषम्। लवणं सैन्धवं नोष्णमम्लमामलकं तथा, अर्कागुरुगुडूचीनां तिक्तानाम् उष्णमुच्यते। किञ्चिदम्लं हि सङ्ग्राहि किञ्चिदम्लं भिनत्ति च, यथा कपित्थं सङ्ग्राहि भेदि चामलकं तथा। पिप्पली नागरं वृष्यं कटुचावृष्यमुच्यते, कषायः स्तम्भनः शीतः सोभयायामतोऽन्यथा। तस्माद्रसोपदेशेन न सर्वं द्रव्यमादिशेत्, दृष्टं तुल्यरसेऽप्येवं द्रव्ये द्रव्ये गुणान्तरम्। रौक्ष्यात् कषायो रूक्षाणामुत्तमो मध्यमः कटुः, तिक्तोवरस्तथोष्णानामुष्णत्वाल्लवणः परः। मध्योऽम्लः कटुकश्चान्त्यः स्निग्धानां मधुरः परः, मध्योऽम्लो लवणश्चान्त्यो रसः स्नेहान्निरुच्यते। मध्योत्कृष्टावराः शैत्यात् कषायस्वादुतिक्तकाः, स्वादुर्गुरुत्वादधिकः कषायाल्लवणो वरः। अम्लात् कटुस्ततस्तिक्तो लघुत्वादुत्तमोत्तमः, केचिल्लघूनामवरमिच्छन्ति लवणं रसम्। गौरवे लाघवे चैव सोवरस्तुभयोरपि, परञ्चातो विपाकानाल्लक्षणं सम्प्रवक्ष्यते। कटुतिक्तकषायाणां विपाकः प्रायशः कटुः, अम्लोऽम्लं पच्यते स्वाधुर्मधुरं लवणस्तथा। मधुरो लवणाम्लौ च स्निग्धभावात्त्रयो रसाः, वातमूत्रपुरीषाणां प्रायो मोक्षे सुखामताः। कटुतिक्तकषायास्तु रूक्षभावात्त्रयो रसाः, दुःखाय मोक्षे दृश्यन्ते वातविण्मूत्ररेतसाम्। शुक्रः बद्धविण्मूत्रो विपाको वातलः कटुः, मधुरः सृष्टविण्मूत्रो विपाकः कफशुक्रलः। पित्तकृत्सृष्टविण्मूत्रः पाकोऽम्लः शुक्रनाशनः, तेषां गुरुः स्यान्मधुरः कटुकाम्लावतोऽन्यथा। विपाकलक्षणस्याल्पमध्यभूयिष्ठतां प्रति, द्रव्याणां गुणवैशेष्यात् तत्र तत्रोपलक्षयेत्। मृदुतीक्ष्णगुरुलघुस्निग्धरूक्षोष्णशीतलं, वीर्यमष्टविधं केचित् केचिद्विविधमास्थिताः। शीतोष्णमिति वीर्यन्तु क्रियते येन या क्रिया, नावीर्यं कुरुते किञ्चित् सर्वा वीर्यकृता क्रिया। रसो निपाते द्रव्याणां विपाकः कर्मनिष्ठया,
वीर्यं यावदधिवासान् निपाताच्चोपलभ्यते। रसवीर्यविपाकानां सामान्यं यत्र लक्ष्यते, विशेषः कर्मणां चैव प्रभावस्तस्य सस्मृतः। कटुकः कटुकः पाके वीर्योष्णश्चित्रको मतः, तद्वद्दन्ती प्रभावात्तु विरेचयति मानवम्। विषं विषग्नमुक्तं यत् प्रभावस्तत्र कारणम्, ऊर्ध्वानुलोमिकं यच्च तत्प्रभावप्रभावितम्। मणीनां धारणीयानां कर्म यद्विविधात्मकं, तत्प्रभावकृतं तेषां प्रभावोचिन्त्य उच्यते। सम्यग्विपाकवीर्याणि प्रभावश्चाप्युदाहृतः, किञ्चिद्रसेन कुरुते कर्म वीर्येण चापरम्। द्रव्यं गुणेन पाकेन प्रभावेण च किञ्चन, रसं विपाकस्तौ वीर्यं प्रभावस्तानपोहति। बलसाम्ये रसादीनामिति नैसर्गिकं बलम्। षण्णां रसानां विज्ञानमुपदेक्ष्याम्यतः परम्। स्नेहनप्रीणनाह्लादमार्दवैरुपलभ्यते, मुखस्थो मधुरश्चास्यं व्याप्नुवन् लिम्पतीव च। दन्तहर्षान्मुखास्रावात् स्वेदनान्मुखबोधनात्, विदाहाच्चास्य कण्ठस्य प्राश्यैवाम्लं रसं वदेत्। प्रलीयन् क्लेदविष्यन्दमार्दवं कुरुते मुखे, यः शीघ्रं लवणो ज्ञेयः स विदाहान्मुखस्य च। संवेजयद्यो रसानां निपाते तुदतीव च, विदहन्मुखनासाक्षि संस्रावी स कटुः स्मृतः। प्रतिहन्ति निपाते यो रसनं स्वदतेन च, स तिक्तो मुखवैषद्यशोषप्रह्लादकारकः। वैषद्यस्तम्भजाड्यैर्यो रसनं योजयेद्रसः, बध्नातीव च यः कण्ठं कषायः स विकास्यपि। एवमुक्तवन्तं भगवन्तमात्रेयमग्निवेश उवाच। भगवन्, श्रुतमेतदवितथमर्थसम्पद्युक्तं भगवतो यथावत् द्रव्यगुणकर्माधिकारे वचः, परन्त्वाहारविकाराणां वैरोधिकानां लक्षणमनतिसंक्षेपेण उपदिश्यमानं शुश्रूषामः इति। तमुवाच भगवान् आत्रेयः। देहधातुप्रत्यनीकभूतानि द्रव्याणि देहधातुभिर्विरोधमापद्यन्ते, परस्परगुणविरुद्धानि कानिचित् संयोगात् संस्कारादपराणि, देशकालमात्रादिभिश्चापराणि, तथा स्वभावादपराणि। तत्र यान्याहारमधिकृत्य भूयिष्ठमुपयुज्यन्ते, तेषामेकदेशं वैरोधिकमधिकृत्योपदेक्ष्यामः। न मत्स्यान् पयसा सह अभ्यवहरेत्। उभयं ह्येतन्मधुरं मधुरविपाकं महाभिष्यन्ति शीतोष्णत्वाद्विरुद्धवीर्यं, विरुद्धवीर्यत्वाच्छोणितप्रदूषणाय महाभिष्यन्दित्वान्मार्गोपरोधाय च। तन्निशम्यात्रेयवचनमनु भद्रकाप्योऽग्निवेशमुवाच। सर्वानेव मत्स्यान् पयसा सह अभ्यवहरेदन्यत्रैकस्माच्चिलिचिमात्। स पुनः शकली लोहितनयनः सर्वतो लोहितराजी रोहिताकारः प्रायो भूमौ चरति। तञ्चेत् पयसा सहाभ्यवहरेन्निःसंशयं शोणितजानां विबन्धजानाय च व्याधीनामन्यतममथवा मरणं प्राप्नुयादिति। नेति भगवान् आत्रेयः। सर्वानेव मत्स्यान् न पयसा सहाभ्यवहरेद्विशेषतस्तु चिलिचिमं, स हि महाभिष्यन्दित्वात् स्थूललक्षणतरानेतान् व्याधीनुपजनयति आमविषमुदीरयति च। ग्राम्यानुपौदकपिशितानि च मधुतिलगुडपयोमाशमूलकबिसैर्विरूढधान्यैर्वा नैकध्यमद्यात्। तन्मूलं हि
बाधिर्यान्ध्यवेपथुजाड्यकलमूकतामैण्मिण्यमथवा मरणमाप्नोति। न पौष्करं रोहिणीकं शाकं कपोतान् वा सर्षपतैलभ्रष्टान् मधुपयोभ्यां सहाभ्यवहरेत्। तन्मूलं हि शोणिताभिष्यन्दधमनीप्रतिचयापस्मार शङ्खकगलगण्डरोहिणीनामन्यतमं प्राप्नोति अथवा मरणमिति। न मूलकलशुनकृष्णगन्धार्जकसुमुखसुरसादीनि भक्षयित्वा पयः सेव्यं कुष्ठाबाधभयात्। न जातुकशाकन्न निकुचं पक्वं मधुपयोभ्यां सहोपयोज्यम्। एतद्धि मरणाय अथवा बलवर्णतेजोवीर्योपरोधाय अलघुव्याधये शाण्ढ्याय चेति। तदेव निकुचं पक्वं न माशसूपगुडसर्पिभिः सहोपयोज्यं वैरोधिकत्वात्। तथाम्राम्रातकमातुलुङ्ग निकुचकरमर्दमोच दाडिमामलकान्येवं प्रकाराणि चान्यानि द्रव्याणि सर्वैः चाम्लं द्रवमद्रवैः च पयसा सह विरुद्धम्। तथा कङ्गुवनकमकुष्ठककुलत्थमाशनिष्पावाः पयसा सह विरुद्धाः। पद्मोत्तरिकाशाकं शार्करो मैरेयो मधु च सहोपयुक्तं विरुद्धं वातैः चातिकोपयति। हारिद्रकः सर्षपतैलभृष्टो विरुद्धः पित्तैः चातिकोपयति। पायसो मन्थानुपानो विरुद्धः श्लेष्माणैः चातिकोपयति। उपोदिका तिलकल्कसिद्धा हेतुरतिसारस्य। बलाका वारुण्यासह कुल्माषैरपि विरुद्धा। सैव शूकरवसा परिभृष्टा सद्यो व्यापादयति। मयूरमांसमेरण्डसीसकावसक्तमेरण्डाग्निप्लुष्टमेरण्डतैलयुक्तं सद्यो व्यापादयति। हारिद्रकमांसं हारिद्रसीसकावसक्तं हारिद्राग्निप्लुष्टं सद्यो व्यापादयति। तदेव भस्मपांशुपरिध्वस्तं सक्षौद्रं सद्यो मरणाय। मत्स्यनिस्तालनसिद्धाः पिप्पल्यस्तथा काकमाची मधु च मरणाय। मधुचोष्णमुष्णार्तस्य च मधु मरणाय। मधुसर्पिषि समघृते मधुवारि चान्तरिक्षं समघृतं मधुपुष्करबीजं मधुपीत्वोष्णोदकं भल्लातकोष्णोदकं तक्रसिद्धः कम्पिल्लकः पर्युषिता काकमाची अंगारशूल्यो भासश्चेति विरुद्धानि। इत्येतद्यथाप्रश्नमभिनिर्दिष्टं भवति इति। भवन्ति चात्र श्लोकाः यत्किंचित् दोषमाश्राव्य न निर्हरति कायतः आहारजातं तत्सर्वमहितायोपपद्यते। यच्चापि देशकालाग्निमात्रासात्म्यानिलादिभिः संस्कारतो वीर्यतश्च कोष्ठावस्थाक्रमैरपि परिहारोपचाराभ्यां पाकात् संयोगतोऽपि च विरुद्धं तच्च न हितं हृत्सम्पद्विधिभिश्च यत् विरुद्धं देशतस्तावद्रूक्षतीक्ष्णादिधन्वनि आनूपे स्निग्धशीतादि भेषजं यन्निषेव्यते। कालतोऽपि विरुद्धं यच्छीतरूक्षादिसेवनं शीते काले तथोष्णे च कटुकोष्णादिसेवनं विरुद्धमनले तद्वदन्नपानै चतुर्विधे मधुसर्पिः समघृतं मात्रया तद्विरुध्यते। कटुकोष्णादिसात्म्यस्य स्वादुशीतादिसेवनं यत्तत्सात्म्यविरुद्धं तु विरुद्धं त्वनिलादिभिः। या समानगुणाभ्यास विरुद्धान्नौषधक्रिया
संस्कारतो विरुद्धं तद् यद् भोज्यं विषवद् भवेत्। एरण्डसीसकासक्तं शिखिमांसं यथैव हि विरुद्धं वीर्यतो ज्ञेयं वीर्यतः शीतलात्मकम्। तत्संयोज्योष्णवीर्येण द्रव्येण सह सेव्यते क्रूरकोष्ठस्य चात्यल्पं मन्दवीर्यमभेदनम्। मृदुकोष्ठस्य गुरु च भेदनीयं तथा बहु एतत् कोष्ठविरुद्धं तु विरुद्धं स्यादवस्थया। श्रमव्यवायव्यायामसक्तस्यानिलकोपनं निद्रालसस्यालसस्य भोजनं श्लेष्मकोपनं। यच्चानुत्सृज्य विण्मूत्रं भुङ्क्ते यश्चाबुभुक्षितः तच्च क्रमविरुद्धं स्याद् यच्चातिक्षुद्वशानुगः। परिहारविरुद्धं तु वराहादीन् निषेव्य यत् सेवेतोष्णं घृतादींश्च पीत्वा शीतं निषेवते। विरुद्धं पाकतश्चापि दुष्टदुर्दारुसाधितम् अपक्वतण्डुलात्यर्थपक्वदग्धं च यद्भवेत्। संयोगतो विरुद्धं तद् यथाम्लं पयसा सह अमनोरुचितं यच्च हृद्विरुद्धं तदुच्यते। सम्पद्विरुद्धं तद्विद्यादसंजातरसन्तु यत्। अतिक्रान्तरसं वापि विपन्नरसमेव वा ज्ञेयं विधिविरुद्धं तु भुज्यते निभृतेन यत्। तदेवंविधमन्नं स्याद् विरुद्धमुपयोजितम्। षाण्ढ्यान्ध्यविसर्पदकोदराणां विस्फोटकोन्मादभगन्धराणां मूर्च्छामदाध्मानगलग्रहाणां पाण्ड्वामयस्यामविषस्य चैव किलासकुष्ठग्रहणीगदानां शोथाम्लपित्तज्वरपीनसानां सन्तानदोषस्य तथैव मृत्योर्विरुद्धमन्नं प्रवदन्ति हेतुम्। येषां खल्वपरेषां च वैरोधिकनिमित्तानां व्याधीनामिमे भावाः प्रतिकारा भवन्ति। तद्यथा वमनौ विरेचनै च तद्विरोधिनां च द्रव्याणां संशमनार्थमुपयोगः तथाविधैश्च द्रव्यैः पूर्वमभिसंस्कारः शरीरस्येति। भवतश्चात्र विरुद्धाशनजान् रोगान् प्रतिहन्ति विवेचनं वमनं शमनै चैव पूर्वं वा हितसेवनम्। सात्म्यतोऽल्पतया वापि दीप्ताग्नेस्तरुणस्य च स्निग्धव्यायामबलिनां विरुद्धं वितथं भवेत्। तत्र श्लोकाः मतिरासीन् महर्षीणां या रसविनिश्चये द्रव्याणि गुणकर्मभ्यां द्रव्यसंख्या रसाश्रया। कारणं रससंख्याया रसानुरसलक्षणं परादीनां गुणानां च लक्षणानि पृथक् पृथक्। पञ्चात्मकानां षट्वै च रसानां येन हेतुना ऊर्ध्वानुलोमभाजश्च यद्गुणातिशयाद्रसाः। षण्णां रसानां षट्त्वे च सविभक्ता विभक्तयः उद्देशश्चापवादश्च द्रव्याणां गुणकर्मणि। प्रवरावरमध्यत्वं रसानां गौरवादिषु पाकप्रभावयोर्लिङ्गं वीर्यसंख्या विनिश्चयः। षण्णामास्वाद्यमानानां रसानां यत्स्वलक्षणं यद्यद्विरुध्यते यस्माद् येन यत्कारि चैव यत्। वैरोधिकनिमित्तानां व्याधीनाम् औषधं च यत् आत्रेयभद्रकाप्यीये तत्सर्वमवदन्मुनिः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने आत्रेयभद्रकाप्यीयो नाम षड्विंशोऽध्यायः।